एष रेडियो नेपालः सम्प्रति समाचारः श्रूयन्ताम् प्रस्तोत्री रत्नावली शर्मा। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः नामनाम्नः असंलग्नान्दोलनस्य शिखर सम्मेलने सहभागी भूत्वा ह्यः स्वदेशं प्रत्यागतो वर्तते। स्वदेशं प्रत्यागमनस्य पश्चात् त्रिभुवनान्तर्राष्ट्रिय विमानस्थलस्य अतिविशिष्ट कक्षे संचारकर्मीभिः सह प्रधानमन्त्री प्रचण्डः असंलग्नान्दोलनेन पारस्परिक सद्भावस्य सहयोगस्य सहकार्यस्य च अभिवृद्धये योगदानं विहितम् अस्तीति प्रावोचत्। प्रधानमन्त्री प्रचण्डः पर्वतीय देशो नेपालः जलवायोः परिवर्तन प्रभावेऽस्ति अत्रत्य मानव समुदायानां संरक्षणाय नेपालं समर्थयितुं च आहूतमिति ज्ञापितवान्। प्रधानमन्त्री प्रचण्डः शिखर सम्मेलनस्य अवसरे श्रीलंकायाः राष्ट्रपतिना रणिल विक्रमसिंघे इत्यनेन सह विहिते मेलने दक्षिणैशयिक क्षेत्रीय सहयोग संघटनं गतिशीलं विधातुं देशद्वयस्य संयुक्त सहकार्यस्य विषये विमृष्टं चास्तीति असूचयत्। प्रधानमन्त्री प्रचण्डः सत्य निरूपण मेलायोग सम्बद्धं विधेयकं संसदः आगामिनी अधिवेशने सहमत्या पारितीकरिष्यते एतदर्थं प्रमुख राजनीतिक दलैः सह विमृश्यमानमस्तीति अज्ञापयत्। प्रधानमन्त्री प्रचण्डः सर्वकारस्य कार्याणां प्रभावकारितायाः अभावे मन्त्रिभिः स्वस्य दायित्वस्य प्रभावकारितया पूरणाभावे च मन्त्रिमण्डलं पुनर्घटयितुं शक्यते इति च अज्ञापयत्। प्रधानमन्त्री प्रचण्डः रूस यूक्रेन देशयोर्युद्धे नेपालिनां सहभागितायाः विषयः सर्वकारेण गभीरेण मतोऽस्ति। युद्धे सहभागिनो नेपालिनः स्वदेशं प्रत्यानेतुं सर्वकारेण प्रयासश्च विधीयमानोऽस्ति इति अज्ञापयत्। विमानस्थले प्रधानमन्त्री प्रचण्डः सभामुखेन देवराज घिमिरेण उपप्रधान रक्षा मन्त्रिणा पूर्णबहादुर खड्काभिरेन मन्त्रिभिश्च अभ्यर्थितः आसीत्। सम्मेलनम् अस्यैव माघ मासस्य पञ्चमे षष्ठी च दिवसयोः गणतन्त्र युगाण्डा देशस्य राजधान्यां कम्पाला स्थाने सम्पन्नं वर्तते। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः बीपी कोइराला स्वास्थ्य विज्ञान प्रतिष्ठानस्य उपकुलपतिं तत्कालं कार्यकारिण्याः समितेः उपवेशम् आह्वातुं निर्दिशति। प्रधानमन्त्री प्रचण्डः प्रतिष्ठानस्य उपकुलपतिं डाक्टर प्रहलाद कार्कीणं ह्यः सिंहप्रासादवर्तिनि प्रधानमन्त्री कार्यालयम् आहूय कार्यकारिण्या समितेः उपवेशम् आह्वातुं निरदिशत्। अत्रान्तरे प्रधानमन्त्री प्रचण्डः प्रतिष्ठानस्य सहकुलपतिं स्वास्थ्य जनसंख्या मन्त्रिणं मोहन बहादुर बस्नेत इत्यमुं विध्यनुसारेण ह्यस्तन दिवसात् 21 दिनानां समयं प्रदाय प्रतिष्ठानस्य सभाया उपवेश दिनांकं निश्चेतुं निरदिशत्। प्रधानमन्त्री प्रचण्ड असैव माघ मासस्य द्वितीय दिवसे स्वास्थ्य जनसंख्या मन्त्रिणं बस्नेत इत्यमुं बीपी कोइराला स्वास्थ्य विज्ञान प्रतिष्ठानस्य शिक्षकाणां कर्मचारिणां चिकित्सकानां समस्यां समाधातुं निर्दिष्टवान् आसीत्। राष्ट्रपतिना रामचन्द्र पौडेलेन बौद्ध तीर्थस्थलानां भ्रमणं प्रपूर्य प्रत्यावर्तिताः बौद्ध लामा गुरवः सप्रमाणपत्रं सम्मानिताः सन्ति। शीतल निवासवर्तिनी राष्ट्रपतिः कार्यालये ह्यः आयोजिते विशेष समारोहे राष्ट्रपतिः पौडेलः नेपालस्य लुम्बिन्यः सहितानां भारतस्य बोधगया सारनाथ कुशीनगराणां बौद्ध तीर्थस्थलानां भ्रमणं प्रपूर्य प्रत्यावर्तितान् बौद्ध धर्मस्य लामा गुरून् सप्रमाणपत्रं सममानयत्। बौद्ध धर्म प्रवर्धन गुम्बा विकास समितेः समन्वयेन नेपालात् लामा धर्म गुरवः गत पौष मासस्य 27 दिवसात् असैव माघ मासस्य 5 दिवसं यावत् नेपालस्य भारतस्य च बौद्ध तीर्थस्थलानां भ्रमणं विहितवन्तः आसन्। सभामुखेन देवराज घिमिरे विधेयेन प्रतिनिधि सभायाः विषयगत समितेः सभापतिभिः सह समितौ विद्यमानानां विधेयकानाम् अवस्थायाः कार्यतालिकां विधाय प्रतिनिधि सभायाः उपवेशम् अग्रे वर्धनस्य च विषयेषु विमृष्टं वर्तते। सिंहप्रासादवर्तिनि सभामुखस्य घिमिरे विधस्य कार्यकक्षे ह्यः सम्पन्ने उपवेशे संसदं प्रभावकारिणीं विधातुम् आगामिनः शीतकालिकात् अधिवेशनात् कार्यतालिकां निर्माय अग्रे वर्धनस्य विषये विमृष्टमिति सभामुख घिमिरे अज्ञापयत्। उपवेशे विभिन्नानां समितीनां सभापतिभिः विधीयमानानां कार्याणां विधेयकस्य अवस्थायाः विषये च विवरणं प्रस्तुतम् आसीत्। प्रतिनिधि सभायाः शिक्षा स्वास्थ्य सूचना प्रविधि समित्या विभिन्नानां सांविधानिक निकाय
सांविधानिकायोगानां पदाधिकारिभिः सह विद्यालय शिक्षा विधेयकम् आधृत्य परामृष्टं वर्तते। समितेः ह्यस्तनोपवेशे मधेश्यायोगस्य, दलितायोगस्य, आदिवासी जनजात्यायोगस्य, थारूआयोगस्य, राष्ट्रिय समावेशायोगस्य, महिलायोगस्य च पदाधिकारिणः विद्यालयस्तरे दलित जनजाति मधेशी चेत्यतेषां पारम्परिकं ज्ञानं शिल्पं च पाठ्यक्रमे समावेष्टुं परामृशन्। आयोगानां पदाधिकारिणः सर्वकारेण प्रस्तुते विधेयके सार्वजनिकी नैजी शिक्षायाः दैविध्यं परिहर्तुं विद्यालय व्यवस्थापन समितिषु दलित जनजाति मधेशी मुस्लिम समुदायानां प्रतिनिधित्वं अनिवार्यतया विधातुं परामृशन्। प्रतिनिधि सभायाः अन्तर्गतायाः कृषि सहकारी प्राकृतिक स्रोत समितेः ह्यस्तनोपवेशे मूलभूत सिद्धान्तानां मूल्यमान्यतानां च विपरीततया कार्यक्षेत्रस्य विस्तारेण सहकारी क्षेत्रे समस्या सृष्टेति सम्बद्धजनैः उक्तं वर्तते। समितेः सीमप्रासादे उपविष्टे उपवेशे समस्याग्रस्तानां सहकारी संस्थानां व्यवस्थापन समितेः अध्यक्ष काशीराज दाहालः अनुत्पादक क्षेत्रे निवेशनस्य सहकारी संस्थानां मान्यतायाः विपरीततया कार्यक्षेत्रस्य विस्तारेण सहकारी संस्थासु समस्या सृष्टेति अवोचत्। अध्यक्षो दाहालः सहकारी संस्थानां सञ्चालक समितौ एकस्यैव परिवारस्य सदस्यानां विद्यमानताया प्रावधानं निरसनीयं, कृषि सम्बद्धाभ्यः उत्पादमूलिकाभ्यः च सहकारी संस्थाभ्यः प्राथमिकता प्रदातव्या, ऋण प्रदायित्र्यः सहकारी संस्था नियमनीयाश्चेति प्रावोचत्। उपवेशे सांसदः जनतायाः स्वल्पवित्तस्य संकलनस्थलिभ्यः सहकारी संस्थाभ्यः केनचिदपि व्याजेन उन्मुक्तिर्न प्रदातव्येति भाषमाणः समस्याग्रस्त सहकारी संस्थाभ्यः कठोरेण दण्डनं विधाय जनतायै क्षतिपूर्तिः दापनीयेति बलं प्रादुः। उपप्रधान गृहमन्त्री नारायण काजी श्रेष्ठः कारागारान् सुधारगृहाणि सम्पादयानीति धारणां व्यनक्ति। ह्यः सर्लाही जनपदस्य मलङ्गवा स्थाने कारावास भवनम् उद्घाटयन् मन्त्री श्रेष्ठः कारावासान् सुधारगृहाणि सम्पादनीयानीति भाषमाणः कारावासिभिः जनैः यादृशोऽपि अपराध विहितः सन्नपि तेषां जीवनं कष्टकरं कुण्ठितं च न विधातुं बलं प्रादात्। गृहमन्त्री श्रेष्ठः बन्दिजनानां कृते कारावासेषु ध्यानशिबिरं सञ्चाल्यमानमस्तीति असूचयत्। उपप्रधानमन्त्री श्रेष्ठः सर्वकारस्य प्राथमिकतायां सुशासनं, समृद्धिः, सामाजिक न्यायश्च वर्तन्ते इति भाषमाणः सम्प्रति सर्वकारेण आर्थिक विकासः, प्रगतिः, समृद्धिश्च प्राथमिकतायां स्थापिताः सन्तीति असूचयत्। भौतिक पूर्वाधार यातायात मन्त्री प्रकाश ज्वाला भाषते यान चालकानुमति पत्रस्य समस्यायाः स्थायी समाधानत्वेन कार्याणि विधीयमानानि वर्तन्ते। मन्त्रालये ह्यः प्रदेश सर्वकाराणां यातायात मन्त्रिभिः सह समन्वयोपवेशे मन्त्री ज्वाला यान सञ्चालनानुमति पत्रस्य परीक्षायां कृत्रिम परीक्षार्थिनः सहभागिनो जायमानाः सन्तीति विषये अनुसन्धान समित्या अनुसन्धानं विधीयमानमस्ति। दोषिणो दण्डनस्य परिधौ आनेष्यन्ते एवेति प्रतिबद्धतां व्यक्तवान्। मुद्रणाय अवशिष्टेषु 14 लक्षेषु यानचालकानुमतिपत्रेषु 6 लक्ष्यानि यानचालकानुमतिपत्राणि तत्कालं मुद्रणाय प्रेषयितुं पूर्वकार्यं विहितमस्तीति मन्त्री ज्वाला असूचयत्। नेकपा एमाले दलेन जनपद समितिनाम् अधिवेशनेषु निर्वाचिताः जनप्रतिनिधयः कार्यकारी पदेभ्यः प्रत्याशितां प्रस्तोतुं न शक्नुवन्तीति व्यवस्था विहितास्ति। नेकपा एमाले दलस्य प्रचार विभाग प्रमुख राजेन्द्र गौतमः संघीय प्रदेश स्थानीय स्तरेषु निर्वाचिताः जनप्रतिनिधयः जनपद समितेः अधिवेशने कार्यकारिणी अध्यक्ष पदे, सचिव पदे च प्रत्याशितां प्रस्तोतुं न शक्नुवन्तीति अज्ञापयत्। जनपद समितिनाम् उपाध्यक्ष पदे, उपसचिव पदे तु जनप्रतिनिधयः प्रत्याशितां प्रस्तोतुं शक्नुवन्ति। प्रमुखस्य गौतमस्य अनुसारेण प्रतिनिधि सभायाः सदस्याः, राष्ट्रिय सभायाः सदस्याः, प्रदेश सभानां सदस्याः, पालिकानां प्रमुखाः, उपप्रमुखाः, अध्यक्षाः, उपाध्यक्षाः, ओडाध्यक्षाश्च जनपद समितिनाम् अध्यक्ष, सचिव पदाभ्यां प्रत्याशितां प्रस्तोतुं न शक्नुवन्तीति मापदण्डो निर्धारितो वर्तते।
रेडियो नेपालस्य पूर्व प्रशासकीयाधिकृतः सुनील कुमार गुप्ता ह्य दिवंगतः। गुप्ता 49+200 विक्रमवर्षाद् 69+200 विक्रमवर्षं यावत् रेडियो नेपाले कार्यरतः आसीत्। इति समाचारः।